एकादशं दशकं 11 सनकादीनां वैकुण्ठप्रवेशवर्णनं हिरण्यकशिपु हिरण्याक्ष उत्पत्तिवर्णनं च। क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश। मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः। भवद्दिदृक्षोन् भवनं विविक्षोन् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन्। वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान्। तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयन्स्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथौ अथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपं न्यगादीः। त्वदीयभृत्यावथ काश्यपातौ सुरारिवीरौ उदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवाण्यौ। हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषान्यरुन्धां निजवासनान्धौ। तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियां सलिले निमज्य चचार गर्वात् विनदन् गदावान्। ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयन्स्त्वां भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। श्री गुरुवायूरप्पा शरणं। श्री हरये नमः।